आप सुनेंगे उसमें मयूर जो मेरा नाम आया है वो उपलक्षण मात्र है। इसमें हर एक वैद्य उसका नाम यहाँ पर अपेक्षित है। और फिर ये पंक्तियाँ चरक संहिता को आपके हृदय के पास रखकर सुनिएगा। उसके बाद हम पारायण को शुरुआत करेंगे। कि कोई दीवाना कहता है, कोई पागल समझता है, मगर मयूर की बेचैनी बस चरक समझता है। मैं तुझसे दूर कैसा था, तू मुझसे दूर कैसा है, ये तेरा दिल समझता है या मेरा दिल समझता है। जितने बेताब हम चरक को समझने के लिए जानने के लिए हैं, उतना ही बेताब चरक हमें समझने के लिए जानने के लिए है। जितनी मोहब्बत हम उनसे करते हैं उतनी ही मोहब्बत वो हमसे करता है, बशर्ते कि हम उसके करीब जाने की कोशिश करें। उसे शब्दों से तो समझे ही, श्लोकों से तो समझे ही, लेकिन उसके साइलेंस को भी समझे। ये हमारी सच्ची मोहब्बत है उसके प्रति। और जब इस प्रकार का लगाव जुड़ाव हमारा भगवान चरक से हो जाएगा तो हमें अनकही बातें भी समझ में आ जाएगी। बिटवीन द लाइन्स, बिटवीन द वर्ड्स जो चीज़ें हैं, हम शास्त्र को और अच्छी तरह से समझ पाएंगे जब हम ऐसा बॉन्ड उनसे इस्टेब्लिश कर पाएंगे। तो आइए पारायण की इस कड़ी को आगे बढ़ाते हैं। आज हम रोग चतुष्क पर जाने वाले हैं, यानी कि चरक सूत्र स्थान 17वें अध्याय से लेकर 20वें अध्याय तक। जैसे कि हमारी प्रथा रही है, पहले आतुर रक्षा स्तोत्र होगा, फिर 4 अध्यायों का पठन होगा और उसके बाद फिर से आतुर रक्षा स्तोत्र होगा। फिर से आप सभी से रिक्वेस्ट है, भक्ति भाव से पारायण कीजिएगा। जैसा आपको आता है वैसा पढ़िए। श्लोकों में कोई गलती भी हो जाए तो कोई दिक्कत वाली बात नहीं है। इम्पोर्टेंस यहाँ पर भक्ति से जुड़ने का है, कंसिस्टेंसी को इम्पोर्टेंस है और श्लोकों को उच्चारण करने मात्र को इम्पोर्टेंस है। विथ प्रैक्टिस आपका उच्चारण शुद्ध होते जाएगा। जिस किसी को ऐसा करना नहीं पॉसिबल हो रहा है, उन्हीं के लिए ऑडियोज़ बनाए गए हैं, वो आप उसके साथ रेसिटेशन करेंगे तो आपको फ़ायदा होगा। तो आइए शुरुआत करते हैं रोग चतुष्क की। पहले आतुर रक्षा स्तोत्र से। कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याग्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वां ते नमस्कृताः। पान्तु त्वां मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्यः अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षुः सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरस्य पातु विष्णुस्तव पराक्रमम्। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एतादेहे विशेषेण तव नित्या हि देवताः। एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। सप्तदशोऽध्यायः। अथातः कियन्तशिरसियम् अध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। कियन्तशिरसि प्रोक्ता रोगा रुधि च देहिनां कति च प्रणलादीनां रोगा मानविकल्पजाः क्षया कति समाख्याता पीडाका कति चानघ गति कतिविधा च उक्ता दोषाणां दोषसूदन। हुताशवेशस्य वचस्तच्छ्रुत्वा गुरुरब्रवीत् पृष्टवानसि यत्सौम्यं तन्मे शृणु सविस्तरम्। दृष्टा पञ्चशिरो रोगाः पञ्च एव हृदयामयाः व्याधीनां व्याधिका षष्टिर्दोषाणामविकल्पजा दश अष्टौ चक्षया सप्त पीडका मधुमेहिकाः दोषाणां त्रिविधा च उक्ता गतिर्विस्तरतः शृणु। सन्धारणाद्दिवा स्वप्नाद् रात्रौ जागरणात् मदात् उच्चैर्भाष्याद् अवश्यायात् प्रागवातात् अतिमैथुनात् गन्धाद् असात्म्याद् अघाताद् रजो धूम हिमातपात् गुरु अम्लहरिताद् अनाद् अतिशीताम्बुसेवनात् शिरो अभिघाताद् दुष्टां रोदाद् अनाद् बाष्पनिग्रहात् मेघागमनात् मनस्तापात् देशकालविपर्ययात्
वातादयः प्रकुप्यन्ति शिरस्य अस्रं च दुष्यति ततः शिरसि जायन्ते रोगाः विविधलक्षणाः प्राणाप्राणभृतां यत्र श्रुता सर्वेन्द्रियाणि च यद् उत्तम अङ्गम् अङ्गानां शिरस्तद् अभिधीयते अर्धावभेदको वा स्यात् सर्वं वा रुज्यते शिरः प्रतिश्याय मुखनासाक्षी कर्णरोगः शिरोभ्रमः अर्दितं शिरसकम्पो गलमन्याहनुग्रहः विविधाश्च परे रोगा वातादिकृमिसम्भवाः पृथक्तिष्ठास्तु ये पञ्च सङ्ग्रहे परमर्षिभिः शिरोरोगतांस्ताच्छृणु मे यथा स्वैर्हेतुलक्षणैः उच्चैर्भाष्यादिभाष्याभ्यां तीक्ष्णपाणात् प्रजागरात् शीतमारुत्संस्पर्शात् व्यवायाद् वेगनिग्रहात् उपवासादभिघातात् विरेकाद् वमनाद् अति बाष्पशोकभयत्रासाद् भारमार्गातिकर्षणात् शिरोगता शिरा वृद्धो वायुराविश्य कुप्यति ततः शूलं महत्तस्य वातात् समुपजायते निस्तुद्यते वृषं शङ्खो घाटा संविद्यते तथा सम्भ्रूमध्यं ललाटं च तपति वातिवेदनं वध्यते स्वर्णतः श्रोत्रे निष्कृत्येते इवाक्षिणि भूर्णतीव क्षिरः सर्वं सन्धिभ्य इव मुच्यते स्वरत्यति शिराजालं स्तभ्यते च शिरोधरा स्निग्ध उष्णोपम् उपशेते च शिरोरोगो अनिलात्मके कटुअम्ललवणक्षारं मध्यक्रोधातपानलैः पित्तं शिरसि सन्दुष्टं शिरोरोगाय कल्पते दह्यते रुज्यते तेन शिरशीतं सुषूयते दह्यते चक्षुषी तृष्णा भ्रमस्वेदश्च जायते अस्यासुखैः स्वप्नसुखैः गुरुस्निग्धातिभोजनैः श्लेष्मा शिरसि सन्दुष्टाः शिरोरोगाय कल्पते शिरोमन्दरुजन्तेन सुप्तं स्तिमितभारिकं भवत्युत्पद्यते तन्द्रा तथा आलस्यम् अरोचकाः माताच्छूलं भ्रमाकम्पा पित्ताद्दाहो मदस्तृषा कफाद्गुरुत्वं तन्द्रा च शिरोरोगे त्रिदोषजे तिलक्षीरकुडाजीर्णपुटिसङ्कीर्णभोजनात् क्लेदोऽस्रुकफमांसानां दोषलस्य उपजायते ततः शिरसि सङ्क्लेदात् कृमया पापकर्मणा जनयन्ति शिरोरोगं जाता बीभत्सलक्षणं व्यदच्छेदरुजाकण्डु शोकदौर्गन्त्यदुःखितं कृमिरोगातुरं विद्यात् कृमीणां दर्शनेन च शोक उपवासव्यायाम रुक्षशुष्काल्पभोजनैः वायुराविश्य हृदयं जनयत्य उत्तमां रुजं वेपतुर्वेष्टनं स्तम्भाः प्रमोहाः शून्यतादराः हृदि वातातुरेरूपं जीर्णे चत्यर्थवेदना उष्ण अम्ललवणक्षार कटुकाजीर्णभोजनैः मध्यक्रोधातपेश्चराशु हृदि पित्तं प्रकुप्यति वृद्धाः स्तिक्ता वक्रे तिक्तम्ल उद्गीर्णं क्लमाः तृष्णामूर्छा भ्रमस्वेदा पित्तरुद्रोगलक्षणम् अत्यादानं गुरुस्निग्धम् अचिन्त्यम् अचेष्टनं निद्रासुखं च अभ्यधिकं कफरुद्रोगकारणं हृदयं कफरुद्रोगे सुप्तं स्तिमितभारिकं तन्द्रा अरुचिपरितस्य भवत्यश्मावृतं यथा हेतुलक्षणसंसर्गात् उच्यते सन्निपातिकाः हृद्रोगाः कष्टदा कष्टसाध्या उक्तो महर्षिभिः त्रिदोषजेतुरुद्रोगे यो दुरात्मा निषेवते तिलक्षीरगुडादीनि ग्रन्थिस्तस्य उपजायते मर्मेकदेशजे सङ्क्लेदं रसश्चस्य उपगच्छति सङ्क्लेदात् कृमयश्च भवन्ति उपहतात्मनः मर्मेकदेशे ते जाता सर्पन्तो भक्षयन्ति च तुद्यमानं च हृदयं सूचिभिरीव मन्यते छिद्यमानं यथा शस्त्रैर्जातकण्डुं महारुजं हृद्रोगं कृमिजं त्वेते हि लिङ्गैर्बुद्ध्वा सुदारुणं त्वरेतजेतुन्तं विद्वान् विकारं शीघ्रकारिणं द्वयोल्बणैः एकोल्बणैः षट्स्युर्हीनमध्याधिकैश्च षट् समैश्चैको विकारास्ते सन्निपातस्त्रयोदश संसर्गे नवषट्तेभ्य एकवृद्ध्या समैस्त्रयाः पृथक्त्रयश्च तैर्वृद्धिर्व्याधयाः पञ्चविंशतिः यथा वृद्धैस्तथा क्षीणैर्दोषैः स्युः पञ्चविंशतिः वृद्धिक्षयकृतश्च अन्यो विकल्प उपदेक्ष्यते वृद्धिरेकस्य समता च एकस्य संक्षयाः द्वन्द्ववृद्धिः क्षयश्च एकस्य एकवृद्धिर्द्वयो क्षयाः प्रकृतिस्थं यदा पित्तं मारुताश्लेष्मणक्षये स्थानादादाय गात्रेषु यत्र यत्र विसर्पति तदा भेदश्च दाहश्च तत्र तत्र अवस्थिताः गात्रदेशे भवत्यस्य श्रमो दौर्बल्यमेव च प्रकृतिस्थं कफं वायुः क्षीणे पित्ते यदा बलि कर्षेत् कुर्यात् तदा शूलं सशैत्यस्तम्भगौरवं यदा अनिलं प्रकृतिकं पित्तं कफपरीक्षये सन्गृह्णाति तदा दाहाः शूलचस्य उपजायते श्लेष्माणं हि समं पित्तं यदा वातपरीक्षये सन्निरुन्ध्यात् तदा कुर्यात् सतन्द्रा गौरवं ज्वरं प्रवृद्धो यदा श्लेष्मा पित्ते क्षीणे समीरणं रुन्द्यात् तदा प्रकुर्वित् शीतकं गौरवं रुजं समीरणे परीक्षिणे कफपित्तं समत्वगं कुर्वित् सन्निरुन्द आधानो मृत्वग्नित्वं शिरोग्रहं निद्रां तन्द्रां प्रलापं च रुद्रोगं गात्रगौरवं नखादीनां च पीतत्वं शिवनं कफपित्तयोः हीनवातस्य तु श्लेष्मा पित्तेन स हितश्चरन् करोत्यरोचकपाकौ सदनं गौरवं तथा
रुल्लासम् अस्य श्रवणं पाण्डुतां दूयनं मदं विरेकस्य च वैषम्यम् अनलस्य च हीनपित्तस्य तु श्लेष्मा मारुते उपसंहिता स्तम्भं शैत्यं च तोदं च जनयत्यानवस्थितं गौरवं मृत्ताम् अग्निर्भक्ता श्रद्धं प्रवेपणं नखादीनां च शुक्लत्वं गात्रपारुष्यमेव च मारुतस्तु कफे हीने पित्तं च कुपितं द्वयं करोति यानि लिङ्गानि शृणुतानि समासताः भ्रमम् उद्वेष्टनं तोदं दाहं स्फुटनवेपणे अङ्गमर्दं परिशोषन् दूयनं धूपनं तथा वातपित्तक्षये श्लेष्मा स्रोतांस्य पिदद्धद्भृशं चेष्टाप्रणाशं मूर्छां च वाक्सङ्गं च करोति हि वातश्लेष्मक्षये पित्तं देह ओजा स्रंसयेच्चरेत् ग्लानिम् इन्द्रियदौर्बल्यं तृष्णां मूर्छां क्रियाक्षयं पित्तश्लेष्मक्षये वायुर्मर्माणि अतिनिपीडयन् प्राणाश्यति संज्ञां च वेपत्यत्वा नरम् दोषा प्रवृत्ता स्वं लिङ्गं दर्शयन्ति यथा बलं क्षीणा जहति लिङ्गं स्वं समाः स्वं कर्म कुर्वते वातादीनां रसादीनां मलानाम् ओजसस्तथा क्षयास्तत्र अनिलादीनम् उक्तं संक्षीणलक्षणं घट्टते सहते शब्दं न उच्चैर्द्रवति शुल्यते हृदयं ताम्यति स्वल्पचेष्टास्य पीरसक्षये परुषा स्फुटिताम्लाना त्वग्रुक्षा रक्तसंशये मांसक्षये विशेषेण स्विग्रीवा उदरशुष्कता सन्धीनां स्फुटनं ग्लानिरक्षणोर् आयास एव च लक्षणं मेदसि क्षीणे तनुत्वं च उदरस्य च केशलोमनकश्मश्रुद्वीच प्रपत्तनं श्रमः नेयम् अस्ति क्षयलिङ्गं सन्धिशैथिल्यमेव च शिर्यन्त इव चास्तिनि दुर्बलानि लघूनि च प्रततं वातरोगिणी क्षीणे मज्जनि देहिनां दौर्बल्यमुखशोषश्च पाण्डुत्वं सदनं श्रमः क्लैब्यं शुक्रविसर्गश्च क्षीणशुक्रस्य लक्षणं क्षीणे शकृति च अन्त्राणि पीडयत्नीव मारुताः वृक्षस्य उन्मनयं कुक्षिं तिर्यकूर्ध्वं च गच्छति मूत्रक्षये मूत्रकृच्छं मूत्रवैवर्ण्यमेव च पिपासा बाधते चस्य मुखं च परिशुष्यति मलायनानि च अन्यानि शून्यानि च लघूनि च विशुष्कानि च लक्ष्यन्ते यथा स्वं मनसंशये बिभेति दुर्बलो भीक्ष्णं ध्यायति व्यथितेन्द्रियः दुश्चायो दुर्मना रुक्षा श्यामश्चैव ओजसक्षये हृदि तिष्ठति यच्छुद्धं रक्तम् ईशतसपीतकम् ओजशरीरे सङ्ख्यातं तत्नाशात् न विनश्यति प्रथमं जायते हि ओजाः शरीरे अस्मिन् शरीरिणा सर्पिवर्णं मधुरसं लाजगन्धी प्रजायते भ्रमरैः फलपुष्पेभ्यो यथा संम्रियते मधु तद्वत् ओजा स्वकर्मभ्यो गुणैः संम्रियते नृणा गुरुस्निग्ध अम्ललवण अन्यति मात्रं समश्नतां नवन्नं च पानं च निद्राम् अस्य सुखानि च त्यक्तव्यायामचिन्तानां संशोधनं कुर्वतां श्लेष्मा पित्तं च मेदश्च मांसं च प्रवर्धते तैः अवृतगतिर्वायुरोजो आदाय गच्छति यदा बस्तिं तदा कृच्छ्रो मधुमेहः प्रवर्तते समावृतस्य पित्तस्य कफस्य च मुहुर्मुहुर् दर्शयत्याकृतिं गत्वा क्षयम् अप्यायते पुनः उपेक्षायस्य जायन्ते पीडका सप्तदारुणाः पांसरेषु अवकाशेषु मर्वस्वपि च सन्धिषु शराबिका कच्छपिका जालिनी सर्षपी तथा अलजी विनताख्या च विद्रधी च इति सप्तमी अन्त्रोन्नता मध्यनिम्ना श्यावा क्लेदरुगान्विता शराबिका स्यात् पीडका शरावाकृति संस्थिता अवगाढारति निस्तोदा महावास्तु परिग्रहा श्लक्ष्णा कच्छपपुष्टा वा पीडका कच्छपी मता स्तब्धा सीरा जालवती स्निग्धा स्नावा महाशया रुजानिस्तोद बहुला सूक्ष्मछिद्रा च जालिनी पीडका नतिमहती क्षिप्रपाका महारुजा सर्षपी सर्षपभाभिः पीडकाभिश्चिता भवेत् दहति त्वचम् उत्थाने तृष्णा मोहज्वरप्रदा विसर्पत्यनिशं दुःखाद्दहत्या अग्निरवालजी अवगाढा रुजा क्लेदा पृष्ठे वाप्योदरे अपि वा महती विनता नीला पीडका विनता मता विद्रतिं द्विधाम् आहुर्बाह्याभ्यन्तरीं तथा बाह्यात्वक्स्नायुमांसोत्था कण्डराभा महारुजा शीतकान्यविद्धायुष्ण वृक्षशुष्कातिभोजनात् विरुद्धाजीर्णसङ्क्लिष्टं विषम् असात्म्यभोजनात् व्यापन्नं बहुमद्यत्वाद् वेगसन्धारणात् श्रमात् जिह्वाव्यायामशयनात् अतिभाराध्वमैथुनात् अन्तःशरीरे मांसासृक् आविशन्ति यदा मलाः तदा सञ्जायते ग्रन्थिर्गम्भीरस्तासु दारुणा हृदये क्लोम्नि व्यकृति प्लीः कुक्षौ च वृक्कयोः नाभ्यां वंक्षणयोर्वापि बस्तौ वा तीव्रवेदना दुष्टरक्तातिमात्रत्वात् सः वै शीघ्रं विधीयते ततः शीघ्रविदाहित्वात् विद्रद्यति अभिधीयते विदच्छेद्भ्रमन् अनाह शब्दस्फुरणसर्पणैः वातिकिं पैतिकिं तृष्णा दाहमोहमदज्वरैः जृम्भोत्क्लेशरुचिस्तम्भशीतकैः श्लेष्मिकं विदुः सर्वासु च महच्छूलं विद्रधीषूपजायते शस्त्राशस्त्रेऽभिदध्यत् इव च उल्मिकेरेव दह्यते विद्रति व्यम्लता याता वृश्चिकैरिव दुष्यते तनु वृक्षारुणं श्यावं फेनिलं वातविद्रति तिलमाशकुलोत्थोद सन्निवं पित्तविद्रति श्लेष्मिकी स्रवति श्वेतं पिच्छलं बहलं बहु लक्षणं सर्वम् एव एतद् भजते सान्निपातिकी
अतासां विद्रधीनां साध्यासाध्यतु विशेषज्ञानार्थं स्थानकृतं लिङ्गविशेषम् उपदेक्ष्यामः। तत्र प्रधानमर्मजायां विद्रध्यायां रुद्घट्टन तमक प्रमोहक कास श्वासाः क्लोमजायां पिपासा मुखशोषगलग्रहाः यकृज्जायां श्वासाः प्लीहाजायाम् उच्छ्वास उपरोधाः कुक्षिजायां कुक्षिपार्श्वान्तरांशूलं वृक्कजायां पृष्ठकटिग्रहाः नाभिजायां हिक्का वंशणजायां शक्तिसादाः बस्तिजायां कृच्छपूति मूत्रवर्चस्वत्वं चयति। पक्वप्रभिन्नासूर्ध्वजासु मुखात् स्रावः स्रवति अधोजासु गुदात् उभयस्तस्तु नाभिजासु आसां ऋत्नाभिबस्तिजाः परिपक्वाः सान्निपातिकी च मरणाय शेषाः पुनः कुशलम् आशुप्रतिकारिणां चिकित्सकम् आसाद्योपशाम्यन्ति। तस्माद् अचिरोत्थितां विद्रधिं शस्त्रसर्पविद्युद् अग्नितुल्यां स्नेहविरेचनैः आश्रवे उपक्रमेत् सर्वशो गुल्मवच्चैति भवन्ति च अत्र। विना प्रमेहम् अप्येता जायन्ते दुष्टमेधसा तावच्चेता न लक्ष्यन्ते यावत् वास्तु परिग्रहा श्राविका कच्छपिका जालिनी चैति दुस्सहाः जायन्ते ता हि अतिबलाः प्रभूत श्लेष्ममेधसाः सर्षपी चालजी चैव विनता विद्रची च याः साध्यापित्तोल्बणास्तास्तु सम्भवन्त्यल्पमेधसाः मर्मसोंसे गुदे पाण्योः स्तने सन्धिषु पादयोः जायन्ते यस्य पीडिकाः स प्रमेही न जीवति तथान्या पीडका सन्ति रक्तपीतासितारुणाः पाण्डुरा पाण्डुवर्णाश्रभस्माभ्यां मेचकप्रभाः मृद्गश्चकठिनाद्याश्चन्याः स्थूलाः सूक्ष्मास्तथा पराः मन्दवेगा महावेगाः स्वल्पशूला महारुजा ता बुद्ध्वा मारुतादीनां यथा स्वैर्हेतुलक्षणैः ब्रूयाद् उपचरेच्चाशु प्रागुपद्रवदर्शनात् पृक्श्वास मांससङ्कोथ मोहहिक्कामदज्वराः विसर्पमर्मसंरोधाः पीडकानुपद्रवाः क्षयस्थानञ्च बुद्धिश्च दोषाणां त्रिविधा गतिः ऊर्ध्वं चादश्च तिर्यकश्च विज्ञेया त्रिविधा परा त्रिविधा च परा कोष्ठशाखामर्मास्ति सन्धिषु इत्युक्ता विधिभेदेन दोषाणां त्रिविधा गतिः क्षयप्रकोपप्रशमाः पित्तादीनां यथाक्रमं भवन्त्येकैकशा षट्सु कालेषु अप्रगामादिषु गतिकालकृता च एषा चयाद्या पुनरुच्यते गतिश्च द्विविधा दृष्टा प्राकृति वैकृति चया पित्तादेव उष्मणापक्तिर् नराणाम् उपजायते तच्च पित्तं प्रकुपितं विकारान् कुरुते बहुन् प्राकृतस्तु बलं श्लेष्मा विकृतो मल उच्यते स च एव ओजा स्मृता काये स च पापमुपदिश्यते सर्वा हि चेष्टा वातेन सप्राणा प्राणिनां स्मृताः तेन एव रोगा जायन्ते तेन च एव उपरुध्यते नित्यं सन्निहितां मित्रं समीक्षाम् आत्मनमात्मवान् नित्यं युक्ता परिचरेत् इच्छेत् नायुरनित्वरं तत्र श्लोको शिरोरोगा सरुद्रोगा रोगा मानविकल्पजाः क्षयास पीडकाश्च उक्ता दोषाणां गतिरेव च कियन्त शिरसि अस्मिन्नध्याये तत्त्वदर्शिना ज्ञानार्थं विषजां चैव प्रजानां च हितैषिणा इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने कियन्त शिरसियो नाम सप्तदशोऽध्यायः। अष्टादशोऽध्यायः अर्थात् स्त्रीशोथ्यम् अध्यायं व्याख्यास्यामः इति अस्माः भगवानात्रयः त्रयः शोथा भवन्ति वातपित्तश्लेष्मनिमित्ताः ते पुनर्द्विविधा निजागन्तु भेदेन तत्रागन्तवच्छेदन भेदन क्षणन भञ्जन पिच्छन उत्पेषण प्रहार वधन बधन वेष्टन व्यदन पीडनादिभिर्वा भल्लातक पुष्प फल रसात्मगुप्ता शुक कृमि शुक हित पत्रलतागुल्म संस्पर्शनैर्वा स्वेदन परिसर्पण मूत्रेणैर्वा विषूणां सविष प्राणिदंष्ट्रादन्त विषाण नख निपातैर्वा सागर विषवात हिम दहन संस्पर्शनैर्वा शोथाः समुपजायन्ते ते पुनर्यथास्वं हेतुव्यञ्जनैरादावोपलभ्यन्ते निजव्यञ्जनैः एकदेशविपरीतैः बन्धमन्त्रागद प्रलेप प्रताप निर्वापन आदिभिर्च उपक्रमैः उपक्रम्यमाणाः प्रशान्तिम् आपद्यन्ते निजाः पुनः स्नेह स्वेद वमन विरेचन अस्थापन अनुवासन शिरोविरेचन नाम अयथावत् प्रयोगात् मिथ्या संसर्जनाद्वा छर्दी अलसक विसूचिका श्वासकासातिसार शोषपाण्डु रोग उदर ज्वर प्रदर भगंदर अर्श विकार अतिकर्षणैर्वा कुष्ठकण्डु पीडकादिभिर्वा छर्दिक्षवतुद्गार शुक्रवात मूत्र पुरुष वेगधारणैर्वा कर्मरोगोपवासाद्व कर्षितस्य वा सहसा अतिगुर्व अम्ल लवण पिष्टान्न फल शाक राग दधि हरितक मद्य मंदक विरूढ़ नव शुक शमी धान्य अनुपौदक पिशित तोयप
योगात् मृत्पङ्कलोष्ट्र भक्षणात् प्लवनाति भक्षणात् गर्भसम्पीडनात् आमगर्भप्रपतनात् प्रजातानां च मिथ्योपचाराद् उदीर्णदोषत्वाच्च शोकाः प्रादुर्भवन्ति इत्युक्तः सामान्यो हेतुः। अयं तु अत्र विशेषः शीतरुक्षलघु विशद शर्म उपवासातिकर्षण क्षपणादिभिर्वायुः प्रकुपितस्त्वक्मांसशोणितादीन् अभिभूय शोकं जनयति। स क्षिप्र उत्थानप्रशमो भवति तथा श्यामारुणवर्णः प्रकृतिवर्णो वा चलस्पन्दनाः खरपरुष भिन्नत्वक्रोमा छिद्यत इव भिद्यत इव पीड्यत इव सूचिभिरिव तुद्यते पिप्पलिकाभिरिव संस्पृयते सर्षपकल्कावलिप्त इव चिमचिमायते संकुच्यत आयम्यत इवेति वातशोथः। उष्ण तीक्ष्ण कटुक क्षार लवण अम्ल अजीर्ण भोजनैः अग्न्यातप प्रतापैश्च पित्तं प्रकुपितं त्वक्मांस शोणितानाभिभूय शोथं जनयति। स क्षिप्र उत्थान प्रशमो भवति। कृष्ण पीत नील ताम्रवभास उष्णो मृदुः कपिल ताम्र रोमा उष्यते धूयते धुप्यते उष्मायते स्विद्यते क्लिद्यते न च स्पर्शम उष्णं च सुषूयत इति पित्तशोथः। गुरु मधुर शीत स्निग्धैः अतिस्वप्न व्यायाम अव्यायामादिभिश्च श्लेष्मा प्रकुपितस्त्वक्मांस शोणितादीन अभिभूय शोथं जनयति। स कृच्छ्रोत्योणप्रशमो भवति। पाण्डुश्वेतावभासो गुरुस्निग्धा श्लक्ष्णा स्थिरा स्त्यानाः शुक्लाग्ररोमा स्पर्शोष्णसहस्रैति श्लेष्मशोथाः। यथा स्वकरणाकृति संसर्गात् द्विदोषजास्त्रयः शोथा भवन्ति यथा स्वकारणाकृतिसन्निपातात् सन्निपातिक एक एव स्वप्तविदो भेदः। प्रकृतिभिस्ताभिस्ताभिर्विद्यमानो द्विविधास्त्रिविधश्चतुर्विधः सप्तविधो अष्टविधश्च शोथ उपलभ्यते पुनश्च एक एव उच्छेदसामान्यात् भवन्ति च अत्र। श्रूयन्ते यस्य गात्राणि स्वपन्ति व रुजन्ति च पिडत्यान्युन्मन्त्याशु वातशोथं तमादिशेत्। यश्चाप्यरुणवर्णाभा शोथो नक्तं प्रणश्यति स्नेहोष्णमर्दनाभ्यां च प्रणश्येत् स च वातिकाः। य पिपासाज्वरार्तस्य दूयते अथ विदय्यते स्विद्यति क्लिद्यते गन्धि स पैत्ताः श्वयतु स्मृतः। यः पीतनेत्रत्वक् पूर्वं मध्यात् प्रशूयते तनुत्वक्षतिसारी च पित्तशोथा स उच्यते। शीतः सक्तगतिर्यस्तु कण्डुमान पाण्डुरेव च निपीडितो नौन्नमति श्वयतु स कफात्मकः। यस्य शस्त्रकुशलच्छिन्ना शोणितान्न प्रवर्तते कृच्छ्रेण पिच्छा सर्वती स चापि कफसम्भवाः। निदान आकृति संसर्गात् श्वयतु स्याद् द्विदोषजाः सर्वाकृतिसन्निपातात् शोथो व्यामिश्रहेतुजाः। यस्तु पादाभिर्निवृत्ताः शोथाः सर्वाङ्गौ भवेत् जन्तोः स च सुकष्टाः स्यात् प्रसृता श्रीमुखाच्चयाः। यश्चापि गुह्यप्रभवा स्त्रिया वा पुरुषस्य वा स च कष्टतमोऽन्यो यस्य च स्युरुपद्रवाः। छर्दी श्वासो अर्चिस्तृष्णा ज्वरो अतिसार एव च सप्तको अयं स दौर्बल्यं शोभो उपद्रवसंग्रहाः। यस्य श्लेष्मा प्रकुपितो जिह्वा मूले अवतिष्ठते आशुषञ्जनैशोथं जायते अस्य उपजिह्विका। यस्य श्लेष्मा प्रकुपिता काकले त्ववतिष्ठते आशुषञ्जनैच्छोफं करोति गलशुण्डिकां। यस्य श्लेष्मा प्रकुपितो गलबाह्ये अवतिष्ठते शनैः सञ्जनैच्छोफं गलगण्डो अस्य जायते। यस्य श्लेष्मा प्रकुपितस्तिष्ठान्तर्गले स्थिरः आशुषञ्जनैच्छोफं जायते अस्य गलग्रहः। यस्य पित्तं प्रकुपितं सरक्तं त्वचि सर्पति शोफं सरागं जनयेत् विसर्पस्तस्य जायते। यस्य पित्तं प्रकुपितं त्वचि रक्ते अवतिष्ठते शोथं सरागं जनयेत् पीडका तस्य जायते। यस्य प्रकुपितं पित्तं शोणितं प्राप्य शुष्यति तिलका पिप्लवो व्यङ्गा नीलिका तस्य जायते। यस्य पित्तं प्रकुपितं शङ्खयोर् अवतिष्ठते श्वयथु शङ्खको नाम दारुणस्तस्य जायते। यस्य पित्तं प्रकुपितं कर्णमूले अवतिष्ठते ज्वरान्ते दुर्जयोन्ताय शोथस्तस्य उपजायते। वातप्लीहाणाम् उद्धूय कुपितो यस्य तिष्ठति शनैः परितुदन् पार्श्वं प्लीहा तस्याभिवर्धते। यस्य वायुप्रकुपितो गुल्मस्थाने अवतिष्ठते शोफं स शूलं जनयन् गुल्मस्तस्य उपजायते। यस्य वायुप्रकुपिता शोफशूलकरश्चरन् वंशनाद्वृषणौ याति वृद्धिस्तस्य उपजायते। यस्य वाता प्रकुपितस्त्वग्मांसान्तरमाश्रिताः शोथं सञ्जनयेत् कुक्षाभ उदरं तस्य जायते। यस्य वातः प्रकुपितं कुक्षिम् आश्रित्य तिष्ठति नादो व्रजतीनपि ऊर्ध्वम् अनाहतस्तस्य जायते। रोगाश्च उच्छेदसामान्याद् अधिमांसार्बुदादयः विशिष्टानां रूपाभ्यां निर्देशा शोथसङ्ग्रहे। वातपित्तकफाः यस्य युगपत् कुपितास्त्रयाः जिह्वामूले अवतिष्ठन्ते विदहन्ताः समृच्छिताः जनयन्ति भृशं शोथं वेदनाश्च पृथक्विधाः।
तं शीघ्रकारिणं रोगं रोहिणीति विनिर्दिशेत्। त्रिरात्रं परमं तस्य जन्तोर्भवति जीवितं। कुशलेन त्वनुक्रान्ताः क्षिप्रं सम्पद्यते सुखी। सन्ति हि एवंविधा रोगा साध्या दारुणसम्मताः। ये हि अनुरूपक्रान्ता मिथ्याचारेण वा पुनः साध्याश्चापि अपरे सन्ति व्याधयो मृदुसम्मताः। यत्नायत्नकृतं येषु कर्म सिद्ध्यत्य संशयम् असाध्यश्च परे सन्ति व्याधयो याप्यसंज्ञिताः। सुसाध्वपि कृतं येषु कर्म यात्राकरं भवेत् सन्ति चाप्यपरे रोगा येषु कर्म न सिद्ध्यति। अपि यत्नकृतं बालेर्नात्तान् विद्वान् उपाचरेत् साध्याश्च एवाप्यासाध्यश्च व्याधयो द्विविधा स्मृताः। मृदुदारुणभेदेन ते भवन्ति चतुर्विधाः। त एव परिसंख्यया विद्यमाना भवन्ति रुजावरणसमुत्थानस्थानसंस्थानानामभिः व्यवस्थाकरणं तेषां यथा स्थूलेषु संग्रहः तथा प्रकृतिसामान्यं विकारेषुपदिश्यते। विकाराणां कुशलो न जिर्यात् कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः। स एव कुपितो दोषाः समुत्थानविशेषताः स्थानान्तरगतश्चैव जनत्यामयान् बहून् तस्माद्विकारप्रकृतिरधिष्ठानान्तराणि च समुत्थानविशेषांश बुद्ध्वा कर्म समाचरेत्। यो हि एतत्त्रितयं ज्ञात्वा कर्माण्यारभते विशक् ज्ञानपूर्वं यथा न्यायं स कर्मसु न मुह्यति। नित्याः प्राणभृतां देहे वातपित्तकफात्रयः विकृताः प्रकृतिस्थावा तान् बुभुत्सेत्। पंडिताः उत्साह उच्छ्वास निश्वास चेष्टा धातु गति समो मोक्षो गतिमतां वायो कर्म विकारजं दर्शनं पक्तिरुष्मा च शुतृष्णा देहमार्दवं प्रभा प्रसादो मेधा च पित्तकर्म विकारजं स्नेहो बन्धा स्थिरत्वं च गौरवं वृषता बलं क्षमाधृतिरलोभश्च कफकर्म विकारजं वाते पित्ते कफे चैव क्षीणे लक्षणमुच्यते कर्मणा प्राकृतात् वा निवृद्धिर्वापि विरोधिना दोष प्रकृतिर्वैशेष्यं नियतं वृद्धिलक्षणं दोषाणां प्रकृतिर्हानिर्वृद्धिश्चैव परीक्षते। तत्र श्लोकः संख्यां निमित्तं रूपाणि शोथानां साध्यतान्न च तेषां विकाराणां शोथांस्तांसां पूर्वजान् विधिभेदं विकाराणां त्रिविधं बोध्यसंग्रहं प्राकृतं कर्मदोषाणां लक्षणं हानिवृद्धिषु वीतमोह रजो दोष लोभमान मदस्पृहा व्याख्यायतवांस्त्रिशोथिये रोगाध्याये पुनर्वसुः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने त्रिशोथियो नाम अष्टादशोऽध्यायः। ऊनविंशोऽध्यायः अथातोष्टोदर्यम् अध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। इय खलु अष्टौ उदराणि अष्टौ मूत्राघाताः अष्टौ क्षीरदोषाः अष्टौ रेतोदोषाः सप्तकुष्ठानि सप्तपीडकाः सप्तविसर्पाः षडतिसाराः षडुदावर्ताः पञ्चगुल्माः पञ्चप्लीहदोषाः पञ्चकासाः पञ्चश्वासाः पञ्चहिक्काः पञ्चतृष्णाः पञ्चछर्दयाः पञ्चभक्तस्य अनशनस्थानानि पञ्चशिरोरोगाः पञ्चरुद्रोगाः पञ्चपाण्डुरोगाः पञ्चोन्मादाः चत्वारो अपस्माराः चत्वारो अक्षिरोगाः चत्वारः करणरोगाः चत्वारः प्रतिशायाः चत्वारो मुखरोगाः चत्वारो ग्रहणिदोषाः चत्वारो मदाः चत्वारो मूर्छायाः चत्वारः शोषाः चत्वारि क्लैब्यानि त्रयः शोफाः त्रीणि किलासानि त्रिविधं लोहितपित्तं द्वौ जरौ द्वौ व्रणौ द्वावायामौ द्वे रुद्रसौ द्वे कामले द्विधम् आमं द्विधं वातरक्तं द्विधम् अरुषांसि एक उरुस्तम्भः एकः सन्न्यासः एको महागतः विंशतिः कृमिजातयः विंशतिः प्रमेयः विंशतिर्योनिव्यापदः इति अष्टचत्वारिंशत् रोगाधिकरणान्यस्मिन् संग्रहे समुद्दिष्टानि। एतानि यथोद्देशम् अभिनिर्देक्ष्यामः। अष्टाउदाराणि इति वातपित्तकफसन्निपात प्लीहबद्ध छिद्रदक ओदराणि अष्टौ मूत्राघाता इति वातपित्तकफसन्निपात अश्मरि शर्करा शुक्रशोणितजाः अष्टौ शिरोदोषाः इति वैवर्ण्यं वैगन्ध्यं वैरस्यं पैच्छिल्यं फेनसंगातो रोक्षं गौरवम् अतिस्नेहश्च अष्टौ रेतो दोषा इति तनुशुष्कं फेनिलम् अश्वेतं पूति अतिपिच्छिलम् अन्यधातुपहितम् अवसादी च सप्तकुष्ठानि इति कपाल औदुम्बर मण्डल ऋष्यजीव पुण्डरीक सिद्मकाकनानि सप्तपीडका इति शराविका कच्छपिका जालिनी सरशपी अलची विनता विद्रदी च सप्तविसर्पा इति वातपित्त कफाग्नि कर्दमक ग्रंथि सन्निपाताख्याः षडतिसारा इति वातपित्त कफसन्निपात भयशोकजाः षडुदावर्ता इति वातमूत्र पुरुष शुक्र छर्दी शबथुजाः पंचगुल्मा इति वातपित्त कफसन्निपात शोणितजाः पंचप्लीहदोषा इति गुल्मेर्व्याख्यातः पंचकासा इति वातपित्त कफ क्षतक्षयजाः पंचश्वासा इति महाऊर्ध्व छिन्नतमक शूद्राः पंचहिक्का इति महती गंभीरा व्यपिता शूद्रान्नजा च
पंचतृष्णा इति वातपित्तामक्षय उपसर्गात्मिका पंचछरदया इति दुष्टार्थसंयोगजा वातपित्तकफसन्निपातोद्रेकात्याश्च पंचभक्तस्य अनशनस्थानानि इति वातपित्तकफसन्निपाताद्वेषः पंचशिरोरोगा इति पूर्वोद्देशम् अभिसम्मस्य वातपित्तकफसन्निपातक्रिमिजः पंचरुद्रोगा इति शिरोरोगैर्व्याख्यातः पंचपाण्डुरोगा इति वातपित्तकफसन्निपातमृद्भक्षणजः पंचोन्मादा इति वातपित्तकफसन्निपातागन्तुनिमित्तः चत्वारोपस्मारा इति वातपित्तकफसन्निपातनिमित्तः चत्वारो अक्षिरोगाश्चत्वारः कर्णरोगाश्चत्वारः प्रतिशायश्चत्वारो मुखरोगाश्चत्वारो ग्रहणीदोषाश्चत्वारो मदाश्चत्वारो मूर्छया इति अपस्मारैर्व्याख्यातः चत्वारः शोषा इति साहससन्धारणक्षय विषमाशनजः चत्वारि क्लैब्याणि इति बीजोपघातात् भङ्गजभङ्गाजरैक्याः शुक्रशयाश्च त्रयः शोथा इति वातपित्तश्लेष्मनिमित्तः त्रीणि किलासानि इति रक्तताम्रशुक्लानि त्रिविधं लोहितपित्तम् इति ऊर्ध्वभागम् अधोभागम् उभयभागञ्च द्वौ ज्वराम् इति उष्णाभिप्रायः शीतसमुत्थश्च शीताभिप्रायश्च उष्णसमुत्थः द्वौ रणाव इति निजश्च आगन्तुजश्च द्वाव आयामव इति बाह्यश्चाभ्यन्तरश्च द्वे गृध्रस्याव इति वाताद्वातकफाश्च द्वे कामले इति कोष्ठाश्रया शाखाश्रया च द्विविधम् आमम् इति अलसको विसूचिका च द्विविधं वातरक्तम् इति गम्भीरम् उत्तानं च द्विविधानि अर्शांसि शुष्कानि आर्द्राणि च एक उरुस्तम्भ इति इत्याम त्रिदोषसमुत्थः एकः सन्न्यास इति त्रिदोषात्मको मनश्शरीराधिष्ठानम् एको महागद इति अतत्वाभिनिवेशः विंशति क्रिमिजातया इति युका पिपलिकाश्च इति द्विविधा बहिर्मलजः केशादा लोमादा लोमद्वीपाः सौरसा औदुम्बरा जन्तुमातरश्च इति षट् शोणितजः अन्तरादा उदरावेष्टा हृदयात् चूरवो दर्भपुष्पाः सौगन्धिको महागुदाश्च इति सप्ताकफजः ककेरुका मकेरुका लेलिहाः सशूलकाः सौसुरादाश्च इति पंचपुरुषजाः विंशतिः प्रमेयः इति उदकमेहश्च इक्षुबालिका रसमेहश्च सान्द्रमेहश्च सान्द्रप्रसादमेहश्च शुक्लमेहश्च शुक्रमेहश्च शीतमेहश्च शणैर्मेहश्च सीकतामेहश्च लालामेहश्च इति दशश्लेष्मनिमित्तः क्षारमेहश्च कालमेहश्च नीलमेहश्च लोहितमेहश्च मञ्जिष्ठामेहश्च हरिद्रामेहश्च इति षट्पित्तनिमित्तः वसामेहश्च मज्जामेहश्च हस्तिमेहश्च मधुमेहश्च इति चत्वारो वातनिमित्तः इति विंशतिः प्रमेयः विंशतिर्योनिव्यापदे इति पातिकी पैतिकी श्लेष्मिकी सन्निपातिकी च इति चतस्रो दोषजः दोषदुष्टे संसर्ग प्रकृतिर्निर्देशैरवशिष्टा षोडश निर्दिश्यन्ते तद्यथा रक्तयोनिश्च अरजस्का च अचरणा च अतिचरणा च प्राक्चरणा च उपप्लुता च परिप्लुता च उदावर्तिनी च कर्णिनी च पुत्रग्नि च अंतर्मुखी च सूचिमुखी च शुष्का च वामिनी च षण्डयोनिश्च महायोनिश्च इति विंशतिर्योनिव्यापदा भवन्ति केवलश्चायम् उद्देशो यथोद्देशम् अभिनिर्दिष्टो भवति सर्व एव निजा विकारा नान्यत्र वातपित्तकफेभ्यो निर्वर्तन्ते यथा हि शकुनिः सर्वदिवसम अपि परिपतन स्वां छायां न अतिवर्तते यथा स्वधातु वैषम्यनिमित्ताः सर्वे विकारा वातपित्तकफान् नातिवर्तन्ते वातपित्तश्लेष्माणां पुनः संस्थान प्रकृति विशेषाणाम् अभिसमीक्ष्य तदात्मकान् अपि च सर्वविकारान् स्थान् एव उपदिश्यन्ति बुद्धिमन्ताः भवतश्चरत् स्वधातु वैषम्य निमित्तजा ये विकारसंगा बहवः शरीरे न ते पृथक् पित्तकफानिलेभ्य आगन्तुस्तेव ततो विशिष्टाः आगन्तुरान् वैति निजं विकारं निजस्तथा आगन्तुम् अपि प्रवृद्धाः तत्रानुबद्धं प्रकृतिं च सम्यक् ज्ञात्वा ततः कर्म समारभेत् तत्र श्लोको विंशकाश्चैकिकाश्चैव त्रिकाश्च उक्तास्त्रत्रयस्त्रयाः द्विकाश्चाष्टौ चतुष्काश्च दश द्वादश पञ्चकाः चत्वारश्चाष्टका वर्गाः षट्को द्वौ सप्तकास्त्रयाः अष्टोदर्ये रोगाणां रोगाध्याये प्रकाशिताः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने अष्टोदर्यो नाम ॐविंशोऽध्यायः विंशोऽध्यायः अथातो महारोगाध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः चत्वारो रोगा भवन्ति आगन्तु वातपित्तश्लेष्मनिमित्ताः तेषां चतुर्णामपि रोगाणां रोगत्वम् एकविधं भवन्ति ऋक्सामान्यात् द्विविधा पुनः प्रकृतिरेषाम् आगन्तुनिज विभागात् द्विविधं च येषाम् अधिष्ठानं मनःशरीर विशेषात् विकाराः पुनरपि अपरिसङ्ख्यया प्रकृति अधिष्ठान लिङ्गायतन विकल्प विशेषा परिसङ्ख्ययत्वात् मुखानि तु खल्वागन्तोर्नखदशन पतनाभिचाराभिशापाभिषंग अभिघात व्यधन बंधन वेष्टन पीडन रज्जु दहन शस्त्राशनि भूतोपसर्गादीनि निजस्य तु मुखं वातपित्तश्लेष्माणां वैषम्यं द्वयोस्तु
खलु आगन्तुनिजयोः प्रेरणमस्सात्मेन्द्रियार्थसंयोगः प्रज्ञाप्रदः परिणामश्चेति सर्वे अपि तु खलु एते अभिप्रवृद्धश्चत्वारो रोगाः परस्परम् अनुबध्नन्ति न च अन्योन्येन सह सन्देहम् आपद्यन्ते। आगन्तुर्हि यथापूर्वं समुत्पन्नो जगन्यं वातपित्तश्लेष्माणां वैषम्यम् आपदयति निजे तु वातपित्तश्लेष्मणः पूर्वं वैषम्यम् आपद्यन्ते जघन्यं यथावम् अभिनिर्वर्तयन्ति। तेषां त्रयाणामपि दोषाणां शरीरे स्थानविभागम् उपदेक्ष्यते तद्यथा वस्तिः पुरुषाधानं कटिः शक्तीनि पादावस्तीनि पक्वाशयश्च वातस्थानानि तत्रापि पक्वाशयो विशेषेण वातस्थानं स्वेदो रसो लसिका रुधिरम् आमाशयश्च पित्तस्थानानि तत्रापि आमाशयो विशेषेण पित्तस्थानम् उरशिरो ग्रीवा पर्वाणि आमाशयो मेदश्च श्लेष्मस्थानानि तत्रापि उरो विशेषेण श्लेष्मस्थानं सर्वशरीरचरास्तु वातपित्तश्लेष्माणः सर्वस्मिन् शरीरे कुपिता शुभाशुभानि कुर्वन्ति प्रकृतिभूताः शुभानि उपचय बलवर्णप्रसादादीनि अशुभानि पुनर्विकृतिम् आपन्ना विकारसंज्ञकानि तत्र विकाराः सामान्यजा नानात्मजाश्च तत्र सामान्यजः पूर्वम् अष्टोदरीय व्याख्याताः नानात्मजाम् इति आहाराध्याय इतिस्तु आहार नानात्मजांस्तु अध्याये अनुव्याख्यास्यामः तद्यथा अशीतिर्वातविकाराः 40 पित्तविकाराः 20 श्लेष्मविकाराः तत्र आदौ वातविकाराणाम् अनुव्याख्यास्यामः तद्यथा नखभेदश्च विपादिका च पादशूलं च पादभ्रंशश्च पादसुप्तता च वातखुड्डता च गुल्फग्रहश्च पिण्डिकोद्वेष्टनं च रुद्रसी च जानुभेदश्च जानुविश्लेषश्च उरुस्तम्भश्च उरुसाधश्च पाङ्गुल्यञ्च गुदभ्रंशश्च गुदारतिश्च वृषणाभिक्षेपश्च शेफस्तम्भश्च वंशनाणाश्च श्रोणिभेदश्च विट्भेदश्च उदावरतश्च खञ्जत्वञ्च कुब्जत्वञ्च वामनत्वञ्च त्रिकग्रहश्च पृष्ठग्रहश्च पार्श्वावमर्दश्च उदराविष्टश्च रुत्मोहश्च रुद्रवश्च वक्षोद्धर्षश्च वक्षोपरोधश्च वक्षस्तोदश्च बाहुशोषश्च ग्रीवास्तम्भश्च मण्यास्तम्भश्च कण्ठोध्वंसश्च हनुर्भेदश्च ओष्ठभेदश्च अक्षिभेदश्च दन्तभेदश्च दन्तशैथिल्यञ्च मुखत्वञ्च वाक्संगश्च कषायस्यता च मुखशोषश्च अरसज्ञता च घ्राणनाशश्च कर्णशूलञ्च अशब्दश्रवणञ्च उच्चैरश्रुतिश्च बाधिर्यञ्च वरत्मस्तम्भश्च वरत्मसङ्कोचश्च तिमिरञ्च अक्षिशूलञ्च अक्षिविदासश्च भ्रूविदासश्च शङ्खभेदश्च ललाटभेदश्च शिरोरुक्च केशभूमिस्फुटनं च अर्दितं च एकांगरोगश्च सर्वांगरोगश्च पक्षवदश्च आक्षेपकश्च दण्डकश्च तमशश्च भ्रमश्च वेपुतुश्च जुर्म्बा च हिक्का च विषादश्च अतिप्रलापश्च रोक्षं च पारुष्यञ्च शावारुणावभासता च अस्वप्नश्च अनवस्थितचित्तत्वं च इति अशीतिर्वातविकारा वातविकाराणाम् अपरिसङ्ख्यानाम् अविष्कृततमा व्याख्याताः। सर्वेषु अपि खलु एतेषु वातविकारेषु उक्तेषु अन्येषु चानुक्तेषु वायोरधिम आत्मरूपम् अपरिणामी कर्मणश्च स्वलक्षणं यद् उपलभ्यते तदप्यवं वा विमुक्तसन्देहा वा तविकाराम् एवाध्यवसन्ति कुशलाः तद्यथा रोक्षं शैत्यं लाघवं वैशद्यं गतिरमूर्तत्वम् अनवस्थितत्वं चैति वायोरात्मरूपाणि एवं विधत्वाच्च वायोः कर्मणः स्वलक्षणम् इदमस्य भवति तं शरीर अवयम् आविशतः तद्यथा स्रंस भ्रंस व्यास संग भेद साध हर्ष तर्षकं पवर्त चालतोद व्यथाश्रेष्ठादीनि तथा खर परुष विशद सुशिरा अरुण वर्ण कषाय विरस मुखत्व शोष शूल सुप्ति संकोच न स्तंभ नखंजनातादीनि च वायुः कर्माणि तैरान्वितं वातविकाराम् एव अध्यवसेत् तम मधुर अम्ल लवण स्निग्ध उष्णैरुपक्रमेत् स्नेह स्वेदास्थापनानुवासनस्तः कर्म भोजनाभ्यंग उत्सादन परिषेकादिभिर्वातहरेर मात्रा कालं च प्रमाणीकृत्यं तत्रास्थापनानुवासनं तु खलु सर्वतुर्वक्रमेभ्यो वाते प्रधानतमं मन्यन्ते विषजाः तद्व्यादित एव पक्वाशयम् अनुप्रविश्य केवलं वैकारिकं वातमूलं छिन्नति तत्रावजितेऽपि वाते शरीरान्तर्गता वातविकाराः प्रशान्तिम् आपद्यन्ते यथा वनस्पतेर्मूले छिन्ने स्कन्दशाखा प्ररोह कुसुमफलपलाशादीनां नियतो विनाशस्तद्वत् पित्तविकारांश्चत्वारिंशतम् अथ ऊर्ध्वम् अनुव्याख्यास्यामः ओषश्च प्लोषश्च दाहश्च दवथुश्च धूमकश्च अम्लकश्च विदाहश्च अन्तर्दाहश्च अंसदाहश्च ऊष्माधिक्यञ्च अतिस्वेदश्च अंगगन्धश्च अंगावदरणं च शोणितक्लेदश्च मांसक्लेदश्च त्वग्दाहश्च त्वगवदरणं च चर्मदलनं च रक्तकोटश्च रक्तविस्फोटश्च रक्तपित्तञ्च रक्तमण्डलानि च हरितत्वं च
हरिद्रत्वं च नीलिका च कक्षा च कामला च तिक्तास्यता च लोहितगन्धास्यता च पूतिमुखता च तृष्णाधिक्यं च अतृप्तिश्च अस्य विपाकश्च गलपाकश्च अक्षिपाकश्च गुदपाकश्च मेढ्रपाकश्च जीवादानं च तमः प्रवेशश्च हरित हरिद्र नेत्रमूत्रवर्चस्त्वं च इति 40 पित्तविकाराः पित्तविकाराणाम् अपरिसङ्ख्यानाम् अविकृशतमा व्याख्यायताः। सर्वेषु अपि खलु एतेषु पित्तविकारेषु उक्तेषु अन्येषु च अनुक्तेषु पित्तस्येदम् आत्मरूपं परिणामी कर्मणश्च स्वलक्षणं यद् उपलभ्य तदवयवं वा विमुक्तसन्देहाः पित्तविकारेम एव अध्यवस्यन्ति कुशलाः तद्यथा औष्ण्यं तैक्ष्ण्यं द्रवत्वम् अनतिस्नेहो वर्णस्य शुक्ल अरुण वर्जो गन्धश्च विस्रो रसौ च कटुक अम्लौ सरत्वं च पित्तस्य आत्मरूपाणि एवं विधत्वा उच्च पित्तस्य कर्मणः स्वलक्षणम् इदमस्य भवति तन्तं शरीर अवयम आविशताः तद्यथा दाह औष्ण्य पाक स्वेद क्लेद कोथ कंडु स्राव रागा यथा स्वं च गंध वर्ण रसाभिर्निर्वर्तनं पित्तस्य कर्माणि तैरान्वितं पित्त विकारम् एव अध्यवस्येत् तम मधुर तिक्त कषाय शीतैः उपक्रमेरुपक्रमेत् स्नेह विरेक प्रदेह परिषेक अभ्यंगादिभिः पित्त हरेर्मात्रा कालं च प्रमाणीकृत्य विरेचनं तु सर्व उपक्रमेभ्यः पित्त प्रधानतमं मन्यन्ते विषज्ञाः तद्व्याधित एव आमाशयम् अनुप्रविश्य केवलं वैकारिकं पित्तमूलम् अपकर्षति तत्राविजिते पित्ते अपि शरीरान्तर्गतः पित्तविकारः प्रशान्तिम् आपद्यन्ते यथा अग्नौ व्यपोढे केवलम् अग्निगृहं शीति भवति तद्वत् श्लेष्म विकारांश 20 ऊर्ध्वं व्याख्यास्यामः तद्यथा तृप्तिश्च तन्द्रा च निद्राधिक्यं च स्थैमित्यं च गुरुगात्रता च आलस्यं च मुखमाधुर्यं च मुखस्रावश्च श्लेष्मोद्गीरणं च मलस्याधिक्यं च बलासकश्च अपक्तिश्च हृदय उपलेपश्च कंठोपलेपश्च धमनी प्रतिश्चयश्च गलगंडश्च अतिस्थौल्यं च शीताग्निता च उदरदश्च श्वेतावभासता च श्वेतमूत्रनेत्रवर्चस्त्वं च इति 20 श्लेष्मविकाराः श्लेष्मविकाराणाम् अपरिसङ्ख्यायानाम् आविष्कृततमा व्याख्याता भवन्ति। सर्वेषु अपि खलु एतेषु श्लेष्मविकारेषु उक्तेषु अनिक्तेषु श्लेष्मण इदम् आत्मरूपं परिणामामि कर्मणश्च स्वलक्षणं यदुपलभ्यं तद् अवयवं वा विमुक्तसन्देहाः श्लेष्मविकारम् एव अध्यवस्यन्ति कुशलाः तद्यथा स्नेह शैत्य शोक्ल्य गौरव माधुर्य स्थैर्य पैच्छिल्यं मार्थ्यानि श्लेष्मण आत्मरूपाणि एवं विधात्वाच्च श्लेष्मणः कर्मणः स्वलक्षणम् इदमस्य भवति तं तं शरीर अवयम् आविशताः तद्यथा श्वैत्य शैत्य कंडु स्थैर्य गौरव स्नेह सुक्ति क्लेद उपदेह बंध माधुर्य चिरकारित्वानि श्लेष्मणः कर्माणि तैरान्विताः श्लेष्म विकाराणाम् एव अध्यवस्येत् तम कटुतिक्त कषाय तीक्ष्ण उष्ण रुक्षेर उपक्रमेत् स्वेद वमन शिरोविरेचन व्यायामादिभिः श्लेष्म हरेर्मात्रां कालञ्च प्रमाणीकृत्य वमनन्तु सर्वोपक्रमेभ्यः श्लेष्मणि प्रधानतमं मन्यन्ते भिषजाः तद्व्याधित एव आमाशयम् अनुप्रविश्य उरोगतं केवलं वैकारिकं श्लेष्मं मूलम् ऊर्ध्वम् उच्छिपति तत्रावजिते श्लेष्माणि अपि शरीरान्तर्गताः श्लेष्मविकाराः प्रशान्तिम् आपद्यन्ते यथा भिन्ने केदारसेतौ शाली यव षष्टिकादीनि निष्यन्दमान्य अम्भसा प्रशोषम् आपद्यन्त तद्वद् इति भवन्ति च अत्र रोगम् आदौ परीक्षेत ततो अनन्तरम् औषधं ततः कर्मभिषक् पश्चात् ज्ञानपूर्वं समाचरेत् यस्तु रोगम् अविज्ञाय कर्माण्यारभते भिषक् अस्य औषधविधानज्ञस्तस्य सिद्धिर्यदृच्छया यस्तु रोगविशेषज्ञाः सर्वभेषजकोविदाः देशकालप्रमाणज्ञस्तस्य सिद्धिरसंशयम् तत्र श्लोकाः संग्रहः प्रकृतिर्देशो विकारणकुरणम् अस्नेद्देहो बन्धो रोगाणां संकीर्णा दोषस्थानानि रोगाणां गणः रूपं पृथक् च दोषाणां कर्म च अपराणाम् इति यत् पृथकत्वेन च दोषाणां निर्दिष्टाः समुपक्रमाः सम्यक् संग्रहति रोगाणाम् अध्याये तत्त्वदर्शिना इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने महारोगाध्यायो नाम 20 अध्यायः समाप्तो रोगचतुष्कः
कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तदनुमन्यतां नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वां ब्रह्माद्याग्नं तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वां ते नमस्कृताः पान्तु त्वां मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्च एव नद्यश्च सर्वा सर्वे च सागराः अग्निरक्षतु ते जिह्वा ब्रह्मणान् वायुस्तथैव च सोमो व्यानन् अपानन् ते पर्जन्या अभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यदिश श्रोत्रे चन्द्रमा पात्ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि औषधयस्तथा आकाशं खाणिते पान्तु देहं तव वसुन्धरा वैश्वानरशिरः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वां सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। धन्यवाद।